दुष्टाय च नमो मे दुष्टमाय चेषुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्रियाय च शीभ्याय च नम ऊर्व्याय चावस्पन्द्याय च नमः स्रोतस्याय च द्वेप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापगजाय च नमो मध्यमाय चापगल्पाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिपर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च कल्याय च नमः श्लोक्याय चावसान्याय च नमो अन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुषेणाय चाशुरताय च नमः शूराय चावभिन्दते च नमो मर्मिणे च रोधिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च।